संस्कृत पाठशालायां सर्वेषां विदुषां छात्राणां स्वागतम् अस्ति। प्रियाः छात्राः, वयम् अधुना उत्कल सर्वकारस्य द्वारा संस्कृत पीजीटी परीक्षायाः कृते अवधि आगता अस्ति। अस्याः कृते वयम् कथं प्रस्तुताः भविष्यामः, तस्य कृते अहम् गौरांगः भवताम् कृते वैदिकसाहित्यस्य उपरि प्रश्नानां संग्रहं कृत्वा आगतः अस्मि। आगच्छन्तु पश्यामः संस्कृतं पाठशालायां कथं पीजीटी परीक्षायाः कृते प्रश्नाः आगच्छन्ति। सर्वप्रथमं वैदिकसाहित्यस्य उपरि केचन प्रश्नाः सन्ति, तेषाम् उपरि वयं चर्चां करिष्यामः। प्रियाः छात्राः, यदि भवन्तः सर्वे ध्यानं यच्छन्ति नूनम् एव पीजीटी संस्कृतस्य परीक्षायाम् उत्तीर्णाः भविष्यन्ति। अतः मम निवेदनमस्ति, भवन्तः सर्वे ध्यानपूर्वकं शृण्वन्तु। यदि कापि समस्या अस्ति तर्हि भवन्तः भवत्याः च प्रश्नाः कर्तुं समर्थाः भविष्यन्ति। आगच्छन्तु पश्यामः केचन प्रश्नाः। सर्वप्रथमम् अस्ति वेदशब्दस्य कः अर्थः। प्रश्नः अस्ति वेदशब्दस्य कः अर्थः। प्रियाः छात्राः, अत्र विकल्पद्वारा अस्ति ज्ञानं, प्रज्ञा, कौशलं, शक्तिः। उत्तरं किं भविष्यति? वेदः अर्थात् ज्ञानम्। किमर्थं ज्ञानं भवति? वेद धातुः वेदशब्दस्य निष्पन्नः अस्ति। वेद धातोः अर्थं ज्ञानम् अस्ति। वेदः औपरोषेयः अस्ति, अर्थात् वेदः केन अपि पुरुषेण न कृतः अस्ति, अतः वेदः ज्ञानम् अस्ति। उत्तरं किं भविष्यति? ज्ञानम्। पुनः अधुना अत्र द्वितीयः प्रश्नः अस्ति अधोलिखितेषु वेदेषु। अधोलिखितेषु वेदेषु कस्मिन् यज्ञसूत्राणि सन्ति? अस्माकं कति वेदाः सन्ति? चत्वारः वेदाः सन्ति, सामवेदः, ऋग्वेदः, यजुर्वेदः, अथर्ववेदः। द्वितीयः प्रश्नः किं कथयति? अधोलिखितेषु वेदेषु कस्मिन् वेदे यज्ञसूत्राणि सन्ति? तर्हि उत्तरं भविष्यति यजुर्वेदः। यजुर्वेदः यजु, ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेद। सामवेद संगीत भवति, ऋग्वेद भवति मन्त्रः, तर्हि यजुर्वेद भवति किं? यज्ञसूत्राणि। किमर्थं? वयं पश्यामः किमर्थं यजुर्वेदः उचितं विकल्पं भविष्यति। यजुर्वेदः सोदां करोति यज्ञेन सह सूत्राणि। अस्य अर्थः भवति यज्ञेन सह अस्य सम्पर्कः अस्ति। कृष्णयजुर्वेद शुक्लयजुर्वेदयोः विभक्तः अस्ति, अतः यजुर्वेदः उचितम् उच्चारणं भविष्यति। तृतीयः प्रश्नः, मनुस्मृतिः भवन्तः सर्वे जानन्ति। मनुस्मृतिः यस्य विषयस्य विषये वर्तते तस्य सम्बन्धः अस्ति। मनुस्मृतिः मनोः स्मृति मनुस्मृति भवति। तर्हि अत्र कथयति कि किम् अर्थशास्त्र, राजनीतिशास्त्र, विधिः, कला। मनुस्मृति किं कथयति? प्रियाः छात्राः, मनुस्मृति विधि अर्थात् नियमानां कृते लिखितमस्ति। यथा मनुस्मृतौ लिखितमस्ति कर्तव्यं किं भवति, धर्मः किं भवति, धर्मस्य किं रक्षणमस्ति, धर्मस्य विधिः का अस्ति। एते सर्वे प्रश्नाः आगच्छन्ति, अतः मनुस्मृति यस्य विषयस्य विषये वर्तते तस्य सम्बन्धः अस्ति किं? विधिः। विधिः अर्थात् नियमः। तर्हि उत्तरं भविष्यति विधिः। मनुस्मृति हिन्दूनां विधिः संहिता, यः समाजः अस्ति, अतः उचितम् उत्तरं भवति विधिः।
पुनः प्रश्नः अस्ति निम्नलिखित वैदिक साहित्येषु कस्मिन् वर्णव्यवस्थायाः चर्चा अभवत्। निम्नलिखितेषु वेदेषु कस्मिन् वेदे वर्णव्यवस्था भवन्तः जानन्ति। वर्णव्यवस्था चत्वारः वर्णाः सन्ति, यथा ब्राह्मणः, शूद्रः, क्षत्रियः, वैश्यः। ब्रह्मं जानाति इति ब्राह्मणः भवन्तः सर्वे जानन्ति। यदा शिशुः जन्मं लभते तदा शूद्ररूपेण गण्यते। अतः श्लोकः अस्ति जन्मनात् जायते शूद्रः, संस्कारात् द्विजोच्यते, वेदभ्यासात् भवेद् विप्रः, ब्रह्मं जानाति इति ब्राह्मणः। अतः अत्र लिखितमस्ति निम्नलिखित साहित्येषु कस्मिन् वर्णव्यवस्था चर्चा भवति। उत्तरं किं भविष्यति? ऋग्वेदे। ऋग्वेदे वर्णव्यवस्थायाः उपरि चर्चा अस्ति, यतः ऋग्वेदः सनातनधर्मस्य प्रारम्भिकः वेदः अस्ति। अस्य वेदस्य बहूनां स्तोत्रेषु नाना वैदिकदेवतानां स्तुतिः स्तोत्राणि सन्ति। यद्यपि तस्मिन् अन्य प्रकाराः सूक्ताः सन्ति, यथा अग्निसूक्त अस्ति, अग्निम् एले पुरोहितम्, यज्ञस्य देवद्वयम्, रोतारं रत्नधातवम्, अर्थात् अग्नि देवता प्रथमदेवता अस्ति, प्रथममन्त्रः अस्ति, एषः मन्त्रः प्रथममन्त्रः अस्ति, अतः वर्णव्यवस्था ऋग्वेदे वर्णिता अस्ति। तदनन्तरम् आगच्छति उपनिषत्। उपनिषत् शब्दस्य तात्पर्यं किम् अस्ति? उपनिषद प्रियः छात्रः, उपनिषत् शब्दः उपोपसर्ग नीस् धातु तप्रत्य उपनिषद् भवति, तर्हि अस्य अर्थः किं भवति? अत्र विकल्पाः सन्ति ज्ञानम्, प्रज्ञा, समीपे वैष्टः, पाठः। ज्ञानं भवति भवन्तः जानन्ति, वेदस्य शब्दस्य अर्थः ज्ञानं भवति, प्रज्ञा अपि बुद्धि भवति, समीपे उपविष्ट अर्थात् समीपे सम्मुखे उपविष्ट वा पार्श्वे उपविष्ट, अतः अस्य उचितं विकल्पं भविष्यति समीपे उपविष्टः। किमर्थं समीपे उपविष्टः भवति? अहम् उक्तवान् उपोपसर्ग अस्ति, उप अर्थात् समीप, उपकुलम् कुलस्य समीपम्, उपगृहम् गृहस्य समीपम्, अर्थात् उपनिषद् अर्थात् समीपे उपविष्टः। गुणज्ञानं प्राप्य शिक्षकस्य समीपे उपविष्टस्य छात्रस्य उल्लेखः अस्ति, अर्थात् उपनिषद् शब्दस्य अर्थः भवति समीपे उपविष्टः। उत्तरं भवति समीपे उपविष्टः। पुनः वयम् अन्यस्य प्रश्नस्य चर्चां करिष्यामः। भारतीयसङ्गीतस्य उत्पत्तिः। निम्नलिखितवैदिकसङ्गीतासु कस्मात् अनुसन्धानं कर्तुं शक्यते? संगीतः, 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 सम अर्थः सामवेदः, सम शब्दस्य अर्थः सामवेदः, अर्थात् उत्तरं किं भविष्यति? ऋग्वेदः, सामवेदः, यजुर्वेदः, अथर्वः। उचितम् उत्तरं भवति सामवेदः, यतोहि सामशब्दस्य अर्थः संगीतेन सह अस्ति, अर्थात् भारतीयसङ्गीतशास्त्रस्य उत्पत्ति सामवेदात् अनुसन्धानं कर्तुं शक्यते, अतः उचितम् उत्तरं भवति ख विकल्पः। अधुना पश्यामः अत्र अस्ति किं भारतीयसङ्गीतस्य उत्पत्तिः वैदिककालात् आरभ्य ज्ञातुं शक्यते। उत्पत्ति संवेदात्, इदमपि पठन्तु, हिन्दू उत्पत्तिका सभ्यता तत्रैव अपि एवं विद्यते। उपनिषदाः सन्ति कति? कति उपनिषदाः सन्ति? उपनिषदाः कति सन्ति, अर्थात् उपनिषद् कति उपनिषदाः सन्ति? तत् मुख्यतया अष्ट अधिक एकशतम् उपनिषदाः सन्ति, परन्तु तत्रैव एकादश उपनिषदाः मुख्याः सन्ति, यथा केन उपनिषद्, कठोपनिषद्, मुण्डकोपनिषद्, माण्डुकोपनिषद्, तैत्तरीयोपनिषद्, वैतरीयोपनिषद्, एते उपनिषदाः मुख्याः सन्ति। तर्हि
अपरः प्रश्नः भवति संस्कार विषये यः वेदः इति ज्ञायते। संस्कार विषये संस्कार कति संस्काराः सन्ति प्रियः छात्रः? षोडश संस्काराः सन्ति। केते संस्काराः? गर्भधानम्, पुंसमयनम्, सीमन्तोनयनम्, जातकर्मः, नामकरणम्, निष्क्रमणम्, अन्नप्राशनम्, चुडाकरणम्, कर्णवेदः, विद्यारम्भः, वेदारम्भः, एतादृशाः षोडश संस्काराः सन्ति। संस्कारविषये कः वेदः कथयति? संस्कार विषये यजुर्वेदः संस्कारार्पणासु सकल्पमस्ति, अतः उचितम् उत्तरमस्ति यजुर्वेदः। संस्कार विषये यजुर्वेदः ज्ञानं प्रयच्छति। अधुना पश्यामः अपरः प्रश्नः। दक्षिणभारतस्य आर्याकरणं कृतवान् इति कथ्यते, यः ऋषिः सः आसीत्। सः ऋषिः कथितवान् यत् वयं आर्यं करवामः, सम्पूर्णं राष्ट्रं आर्यं करवामः, यथात् कृण्वन्तु विश्वम् आर्यम्, एवमपि अस्ति तत् कः उक्तवान्? कः ऋषिः उक्तवान्? उत्तरमस्ति, अत्र वैकल्पाः सन्ति, यज्ञवल्कः, वसिष्ठः, अगस्त्यः, विश्वामित्रः। उचितम् उत्तरमस्ति अगस्त्यः। किमर्थम्? अगस्त्यः ऋषिणां सह सम्बन्धः, ऋषिणा सह सम्बन्धः, अतः एषः उत्तरः भवति अगस्त्यः। दक्षिणभारतस्य आर्यकरण, दक्षिणभारतस्य यादवः प्रथमम् आर्यकरणं कृतवन्तः अगस्त्येन। अगस्त्यमिति प्रथमं तमिल् व्याकरणं सङ्कल्पितं, तस्य भार्यायाः नाम लोपामुद्रा आसीत्, अतः तद्भवति अनेन एव अभवत्। अपरः प्रश्नः भवति पीसामम् अन्वेष्यताम्, पीसामम् कः अन्वेष्यताम्? उत्तरं भवति, अत्र उत्तरमस्ति विष्णुपुराणे। पीसामम् अन्ये सर्वे वेदाः, विष्णुपुराणं तु पुराणानां मध्ये श्रेष्ठः अस्ति, अतः एषः उत्तरः सम्यक् भविष्यति। अपरः प्रश्नः भवति वैदिकजनैः प्रथमं कस्य धातोः प्रयुक्तः? वैदिकजनैः, वैदिकजनाः कस्य धातोः प्रयोगं कृतवन्तः? वैदिककाले कस्य धातोः सर्वप्रथमं प्रयुक्तः आसीत्? अत्र विकल्पाः सन्ति रजतः, सुवर्णः, लौहं, ताम्रम्। उचितम् उत्तरं भविष्यति ताम्रम्। उचितम् उत्तरमस्ति ताम्रम्। ताम्रम् किमर्थम्? ताम्रम् किमर्थम् भविष्यति? यतोहि सर्वप्रथमं वैदिककाले ताम्रस्य प्रयोगः आसीत्। भवन्तः अतः जानन्ति यदा वयं यज्ञं कुर्मः, यज्ञकाले ताम्रपात्रेण सह वयं हवन आदिकं यज्ञादिकं कुर्मः, अतः तस्मिन्नेव समये ताम्रस्य प्रयोगः आसीत्। वैदिकजनाः ताम्रस्य, कांस्यस्य च बहु प्रयोगं कुर्वन्ति स्म। वैदिक आर्याणां मुख्य व्यवहारः आसीत्, मुख्य आहारः आसीत्, आहारः जानन्ति भवन्तः, भोजनम्। यथा उत्कलप्रदेशे भोजनं किमस्ति? किमस्ति उत्कलप्रदेशे भोजनमस्ति? ओदनम्, ओदनम् अन्नम्। तादृशं वैदिक आर्याणां मुख्यः आहारः कः आसीत्? अत्र विकल्पाः सन्ति यवं तण्डुलं च, दुग्धं तस्य उत्पादः च, तण्डुलानि दालानि च, शाकानि फलानि च। उत्तरं किं भविष्यति? दुग्धं तस्य उत्पादः, यतोहि वैदिककाले गोसम्पत् मुख्यसम्पद् आसीत्, जनः गोसेवा अपि कृतवन्तः आसन्, अतः वैदिक अर्थव्यवस्था अधिकतमा गोदुग्ध उत्पादयोः परितः परिभ्रमति स्म, अत एव गावः विचार्यन्ते स्म। अधन्य इत्यर्थः न हन्तव्यः आसीत्, अर्थात्
गावः न हन्तव्यः आसन् अतः तेषां मुख्य आहारः आसीत् किं दुग्धं तस्य उत्पादः। एतादृशः प्रश्नः आगच्छन्ति प्रियः छात्राः। तर्हि यत् ऋग्वैदिक आर्यः कः, ऋग्वैदिक आर्यः कः, तत्रैव उत्तरम् अस्ति। गोपालकः जनः तथ्येन सिद्धान्तः भवन्ति। यथा गौः अनेके सन्दर्भाः सन्ति ऋग्वेदे, अधिकांश युद्धं युद्धस्य कृते अभवत्। गोभ्यः यकानाम् उपहारः प्रायः आसन्, गावः न भूमिः, उपर्युक्त सर्वाणि उचितम् उत्तरम् अस्ति। उपर्युक्त सर्वाणि यतोहि गो वैदिककालस्य मुख्य पशुरूपेण गौः पूजिता आसीत्, गो मातारूपेण अपि एषा विख्याता आसीत्, अतः गो मुख्य रूपेण परिपूजिता आसीत्। गो भूमितः अत्यन्तं मूल्यवान् इति मन्यते स्म, परन्तु परवर्ती वैदिककाले भूमिः अधिकं मूल्यवान् अभवत्, परन्तु सर्वप्रथमं गो मूल्यवान् आसीत्। तदनन्तरं प्रश्नः आगच्छति, अधोलिखितेषु कस्मिन् वेदे प्रारम्भिक वैदिकयुगस्य सभ्यताया विषये सूचनाः प्राप्यन्ते? ऋग्वेदः, यजुर्वेदः, अथर्ववेदः, सामवेदः। उत्तरमस्ति ऋग्वेदः। ऋग्वेदः प्रथमवेदः आसीत्, अतः प्रारम्भिकवैदिकस्य युगस्य ऋग्वेदे परिणिता अस्ति। ऋग्वेदः विश्वस्य प्राचीनतमेषु धर्मग्रन्थेषु अन्यतमः अस्ति। अस्मिन् प्रारम्भिकवैदिकयुगस्य सभ्यतायाः विषये सूचनाः प्राप्यन्ते। अस्मिन् वैदिकसंस्कृतसूत्राणि सन्ति। सामवेदः रागसङ्ग्रहः अस्ति। यजुर्वेदः संस्कारयज्ञविषये वर्तते। अथर्ववेदः मायावृत्तिग्रन्थः अस्ति। प्रारम्भे वेदेषु न गण्यते स्म कः वेदः? अथर्ववेदः। अतः वेदत्रयरूपेण ऋग्यजुस्साम इति वेदाः वेदत्रयरूपेण परिगणिताः आसन्। अपरः प्रश्नः भवति, वैदिकस्य महत्त्वपूर्णः ग्रन्थः कः अस्ति? वैदिकस्य महत्त्वपूर्णः ग्रन्थः कः अस्ति? शतपथब्रह्मण, अथर्ववेद, शुल्लसूत्राः, छन्दोग्योपनिषत्। उत्तरं किं भविष्यति? उत्तरं भविष्यति प्रियः छात्राः, उत्तरं भविष्यति शुल्लसूत्रः। यतोहि तत्र शुल्लसूत्रे गणितस्य विषयाः अपि उल्लिखिताः आसन्। शुल्लसूत्रेषु अग्निवेदीनिर्माण सम्बन्धः ज्यामिति अस्ति। शतपथ ब्राह्मणम्, ब्राह्मणः वेदानां गद्यभाष्यम् इति सूक्तः, शुक्लयजुर्वेदस्य भाष्यम्, छान्दोग्योपनिषदः संस्कृतग्रन्थः अन्तर्निहितः आसीत्। अतः शुल्लसूत्रेषु गणितस्य विषयः अर्थात् गणनव्यवस्था आसीत्। पञ्चदश प्रश्नः भवति, निम्नलिखितयोः कः अस्ति अशुद्धरूपेण मिलितः? तस्य मेलनम् अशुद्धम् अस्ति, शुद्धम् नास्ति। विज्ञानस्य सामवेदज्ञानम्, ऋग्वेदज्ञानस्य सूत्राणि, अथर्ववेदज्ञानम् मायाम्, यजुर्वेदज्ञानम् इत्यस्य यज्ञसूत्रम्। उत्तरं किं भविष्यति? सामवेदः। विज्ञानस्य विषये सामवेदः तत् अशुद्धमस्ति, यतोहि ऋग्वेद तत्र सूत्राणि आसन्, अथर्ववेदे ज्ञान मायारूपेण आसन्, यजुर्वेदे ज्ञानमपि यज्ञसूत्रम् आसीत्, अतः उपयुक्तमेलनम् क उत्तरम् विकल्पम् शुद्धम् भविष्यति। आगच्छन्तु अपरस्य प्रश्नस्य उत्तरम् पश्यामः। अधोलिखितेषु कः मिथ्या यथा प्रति वैदिकसिद्धान्तः अस्ति? क्षत्रियः अथवा योद्धाः शासकाः आगतः पुरुषस्य बाहुभ्याम्। वयं श्लोकं जानीमः, बाहुभ्याम् यथा मुखमासीत् इति श्लोकाः सन्ति। बाहुराजन्यमेव च, ब्राह्मणः मुखमासीत् बाहुराजन्यमेव च इति श्लोकाः विद्यन्ते। अतः अत्र उचितम् उत्तरं भविष्यति ब्राह्मणाः।
त्याजतः वा आगतः पुरुषस्य करणात् तर्हि एषः विकल्पः उचितः अस्ति अतः एषः विकल्पः उचितः भविष्यति। अधोलिखितेषु कः उच्यते वेदान्त इति वेदान्त वेदान्त अर्थात् वेदस्य अन्तः वेदान्तः वेदाङ्ग भवति ब्रह्म भवति उपनिषद् भवति आरण्यक भवति वेदाङ्ग तु न भविष्यति यतोहि वेदाङ्गे षट् वेदाङ्गाः सन्ति वेदस्य अङ्गाः षट् सन्ति के ते यथा छन्द निरुक्त एते षट् अङ्गाः सन्ति तर्हि तत्तु न भविष्यति शिक्षा कल्प निरुक्त छन्द एते न भविष्यन्ति ब्रह्म तत् अपि न भविष्यति उपनिषद् तद् भवितुम् अर्हति वा उपनिषद् आरण्यक किं भवति आरण्यक तु अन्यत् अस्ति अतः उचितम् उत्तरं भवति उपनिषद् उपनिषद् शब्दस्य अर्थः भवन्तः जानन्ति वेदान्त शब्दस्य अत्यन्त अर्थः वेदाः च मूलतः निर्दिष्टः उपनिषद् यतो वैदिककालस्य अन्तिमपदे आगताः वेदाङ्गाः वेदानाम् अङ्गाः सन्ति ते इति विज्ञान कला प्रबन्धः मानववासिन ऋषयः वैदिकग्रन्थानां रूपेण व्याख्यायन्ते स्म आर्यभट्टः एते आसन् अतः उपनिषद् भविष्यति अस्य उत्तरः। अधोलिखितेषु कः यथानुसारेण धर्मस्य स्वरूपं वर्णयति ऋग्वेदः ऋग्वेदधर्मस्य वर्णनं कर्तुं शक्यते तयोः मध्ये आश्चर्य जनक सदृशं भवति वैदिकयज्ञाः द्विविधाः आसन् एतानि सर्वाणि उचितम् उत्तरं भविष्यति एतानि सर्वाणि। ऋग्वैदिकधर्मः अनेकदेवताः पूजयन्ति येषां मूर्तबलाः आसन् प्रकृतेः पूजा अपि तस्मिन् एव समये परिगणिता अस्ति। निम्नलिखितयोः कः ऋग्वेदस्य विषये कथयन्ति सम्यक् न सन्ति ऋग्वेदस्य विषये सम्यक् न कथयन्ति यथा प्रार्थना यज्ञविधिना देवताः पूजिताः आसन् देवाः शक्तिशालिनः इति प्रस्तुताः यः यज्ञैः प्रसन्नः स्यात् अग्निद्वारा देवेभ्यः अर्पणं भवति स्म यज्ञः कृतः मन्दिराणि अत्र उत्तरं भविष्यति मन्दिरेषु यज्ञाः क्रियन्ते स्म मन्दिरेषु यज्ञाः क्रियन्ते स्म एतत् अशुद्धमस्ति यतोहि तस्मिन्नेव समये मन्दिरे यज्ञादिकं नासन् यज्ञादि कुत्र भवति स्म आश्रमेषु यज्ञादि अरण्येषु यज्ञादि एव भवन्ति स्म। अद्य पाठ्यशालायाः अन्तिमः प्रश्नः भवति विंशति प्रश्नः तत्र अस्ति आयुर्वेदः कः आयुर्वेदः आयुर्वेदः सह सम्बन्धः अस्ति आयुर्वेदेन सह कः वेदः सम्बन्धः अस्ति ऋग्वेदः भविष्यति वा यजुर्वेदः भविष्यति वा अथर्ववेदः भविष्यति वा सामवेदः भविष्यति अत्र चत्वारः वेदाः सन्ति कः वेदः आयुर्वेदेन सह सम्पर्कः स्थापयति उचितम् उत्तरं भवति ऋग्वेदः। किमर्थं ऋग्वेदः भविष्यति यतोहि ऋग्वेदः अस्ति आयुर्वेद ऋग्वेदः भवति गन्धर्ववेद सामवेदः भवति धनुर्वेद यजुर्वेदः भवति शिल्पवेद अथर्ववेदः भवति अतः अद्य अस्माकम् अन्तिमः प्रश्नः जातः एतदनन्तरं पुनः भिन्नेषु प्रश्नेषु अस्माकं रुचिवर्धनं भविष्यति अतः अधुना अस्माकं पाठशालायाः परिसमाप्तः भवति अनन्तरं पुनः अन्यान् विषयान् नीत्वा अहं भवतां समीपे आगमिष्यामि अधुना विरामः नेष्यामः धन्यवादः भवतां पुनः स्वागतम् अस्ति।